छन्दस्थायी आवाहनं समर्पयामि। नवग्रहदेवतासमासनं समर्पयामि। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्धाचमनं आचमनं समर्पयामि। कुङ्कुमद्रव्याणाम् अक्षतां समर्पयामि। गन्धं धारयामि। पुष्पाणि पूजयामि। पूजयामि। श्रीमहालक्ष्मी सुगन्धपुष्पाणि लक्ष लक्ष लक्ष्मी दीपानि మణిద్వీపాని మహానులను భువనేశ్వరి సంకల్పం జపించి మణిద్వీపం దేవదేవుల నివాసం కైవల్యం పద్మరాగం సువర్ణమందు 10 అంగుళాల పొడవున చందన సుధయోపానికి మహానులు 64 కళామతలకు మహానులు దీపాన్ని మహాదురాష్ట సిద్ధులు అష్టదిక్కులు దిక్పాలకులు సృష్టికర్తలు సర్వలోకాలు దీపానికి మహానులు కోటి సూర్యుల ప్రచండ కోటి చంద్రుల చల్లని వెలుగు కోటి తారకల వెలుగు వెలుగులు మణిద్వీపానికి మహానులు భువనేశ్వర సంకల్పం నియమించి మణిద్వీపం దేవదేవుల నివాసము అది కంచు గోడల ప్రాకారాలు రావి గోడల చతురస్రాలు ఏడామడల రత్నరాసులు మణిద్వీపానికి మహానులు. సర్వాలు పంచలోహమయ ప్రాకారాలు భుజాధిపతులు మణిద్వీపానికి మహానులు పుష్యరాగముల ప్రాకారాలు మణిద్వీపానికి మహానులు చట్టగోటి ధనవంతుల విద్యలు సర్వసుభవంతుల ఇచ్ఛాశక్తి శ్రీ గాయత్రి జ్ఞానసిద్ధులు ద్వీపానికి మహానులు భువనేశ్వర సంకల్పం నిర్వహించి మణిద్వీపం దేవదేవుల నివాసం అది కైవల్యం మణిమల్లాడే నిత్యదాస్ తత్తల్లాడే చంద్రకాంతము విద్యుల తల మరకతమణులు మణిద్వీపానికి మహానులు కుబేరేంద్ర వరుణదేవులు శుభాను వారి పూర్ణానుమతి వారి వారంలో మణిద్వీపానికి మహానిధులు మణిద్వీపానికి మహానిధులు భువనేశ్వర సంకల్పం జనించి మణిద్వీపం దేవదేవుల నివాసం అది ఏ కైవల్యం అంతింద్రుని సిద్ధశాలు సేనాపతులు మహా సప్తసముద్రమాంతం నిరీక్షచంద్రుడు కిం పురుషాగ్ర నానాజనమణిద్వీపానికి మహానిధులు కోటిల సౌందర్యాలు సకల వేదములు ఉపనిషత్తులు 16 లోకుల పరమసిద్ధులు మణిద్వీపానికి మహానిధులు. దివ్య ఫలములు దివ్య ఫలములు దివ్యాస్త్రములు దివ్య పురుషులు ధరమాతలు దివ్య జగములు దివ్య ప్రవాసాలు అనేక శక్తులు సంతానములు వృక్ష సముదాయాలు మణిద్వీపానికి మహానిధులు భువనేశ్వర సంకల్పాన్ని గ్రహించి మణిద్వీపం దేవదేవ నివాసం అది ఏ కైవల్యం చింతామణులు నవరత్నాలు నూరామణులు నూరామణుల చింతామణి పరమేశ్వర సౌందర్యాన్ని సౌందర్యం మొదలుపెట్టింది మణిద్వీపంలో పరదేవతను నిత్యముఖల జమున సమర్పించి అర్చించింది ఆభరణము సంపదించి మణిద్వీపేశ్వర దీవిస్తుంది నూతన అష్ట సంపదలతో శ్రీ చిత్ర మణిద్వీపం చోట తిష్ట భువనేశ్వర సంకల్పమే జనించిన దేవదేవనామావళి. ఓం నిత్యాయ నమ, ఓం ఆగతాయ నమ, ఓం అనంత నిత్యాయ నమ, ఓం నందిన్యై నమ, ఓం జనరంజన్యై నమో నిత్య. प्रकाशिन्यै नमः, स्वप्रकाश स्वरूपिण्यै नमः। ॐ महालक्ष्म्यै नमः। ॐ महाकाल्यै नमः। ॐ महाकन्याय नमः। ॐ सरस्वत्यै नमः। भोगवैभव सन्धात्रे नमः। ॐ भक्तानुग्रहकारिण्यै नमः। ईशावास्याय नमः। ॐ महामायाय नमः। ॐ उरुल्य महादेव्यै नमः। ॐ महेश्वर्यै नमः। ॐ बाहुर्लेखाय नमः। ॐ परमायै नमः। ॐ शक्तये नमः। ॐ मातृकाबीजरूपिण्यै नमः। नित्यानन्दाय नमः। ॐ नित्यबोधाय नमः। नादिन्यै नमः। ॐ जनमोदिन्यै नमः। ॐ सत्यप्रत्ययिन्यै नमः। स्वप्रकाशात्मस्वरूपिण्यै नमः। ॐ त्रिपुराय नमः। ॐ भैरव्यै नमः। ॐ विद्याय नमः। ॐ तिलोत्तमाय नमः। ॐ काल्यै नमः। ॐ करालवक्त्रान्ताय नमः। ॐ कामाक्षै नमः। ॐ शुभाय नमः। ॐ चण्डिकायै नमः। ॐ चण्डरूपेशाय नमः। ॐ चामुण्डायै नमः। ॐ चक्रधारिण्यै नमः। ॐ त्रैलोकजनन्यै नमः। ॐ देव्यै नमः। ॐ त्रैलोकविजयोत्तमायै नमः। ॐ सिद्धलक्ष्म्यै नमः। सिद्धलक्ष्म्यै नमः। पञ्चिकायै नमः। ॐ वाग्मिने नमः। ॐ हविषे नमः। ॐ पृच्छतिदेवतायै नमः। ॐ देवमात्रे नमः। ॐ सुरेशानाय नमः। ॐ वेदगर्भायै नमः। ॐ अम्बिकायै नमः। ॐ दृत्यै नमः। ॐ सङ्ख्यायै नमः। ॐ साङ्ख्यजातये नमः। ॐ क्रियाशक्त्यै नमः। ॐ प्रकृत्यै नमः। ॐ मोहिन्यै नमः। ॐ मह्यै नमः। ॐ यज्ञविद्यायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ श्रीदेव्यै नमः। ॐ हृदयग्रन्थिभेदिन्यै नमः। सहस्रादित्यसङ्काशायै नमः। ॐ सुभागायै नमः। ॐ यज्ञकर्मस्वरूपिण्यै नमः। ॐ प्रतिज्ञै नमः। ॐ मेनकायै नमः। ॐ देव्यै नमः। ॐ ब्रह्मण्यै नमः। ॐ ब्रह्मचारिण्यै नमः। एकाक्षरपरायै नमः। एकाक्षरपराय नमः। ॐ तारायै नमः। ॐ भवबन्धविनाशिन्यै नमः। ॐ विश्वम्भ्यै नमः। ॐ ज्योतये नमः। ॐ श्रीवाल्यै नमः। ॐ शिवायै नमः। ॐ अवस्यायै नमः। ॐ वैशदेव्यै नमः। ॐ पिसङ्गिलायै नमः। ॐ पिप्पलायै नमः। ॐ विशालाक्ष्म्यै नमः। ॐ रक्षोघ्नै नमः। ॐ सृष्टिकारिण्यै नमः। ॐ दुष्टविद्राविण्यै नमः। ॐ श्रीदेव्यै नमः। ॐ सर्वोपद्रवनाशिन्यै नमः। ॐ शारदायै नमः। ॐ शरसन्धानाय नमः। श्रीदेव्यै नमः। ॐ सर्वभूतप्रपञ्चै नमः। ॐ अयुद्धाय नमः। ॐ युद्धरूपाय नमः। ॐ शान्ताय नमः। ॐ शान्तिस्वरूपिण्यै नमः। ॐ गङ्गायै नमः। ॐ सरस्वती वेणी यमुना नर्मदापगायै नमः। ॐ समुद्रवसनवासाय नमः। ॐ ब्रह्माण्डश्रेणिमेखलाय मेषकाय नमः। ॐ उच्चै नमः। ॐ कात्यायन्यै नमः। ॐ शुभ्राय नमः। ॐ संसारनवतारिण्यै नमः। ॐ कपिलाय नमः। ॐ कीलिकाय नमः। ॐ अशोकाय नमः। ॐ मल्लिका नवमल्लिकायै नमः। ॐ देविकायै नमः। ॐ नन्दिकायै नमः। ॐ शान्तायै नमः। ॐ भञ्जिकायै नमः। ॐ भयभञ्जिकायै नमः। ॐ कौशिक्यै नमः। ॐ वैदिक्यै नमः। ॐ देव्यै नमः। ॐ शौर्याय नमः। ॐ रूपाधिकाय नमः। ॐ अतिभायै नमः। ॐ दिग्वस्त्राय नमः। ॐ नववस्त्राय नमः। नववस्त्राय नमः। ॐ कन्यकायै नमः। ॐ कमलोद्भवाय नमः। श्रियै नमः। ॐ सौम्यलक्षणायै नमः। ॐ अतीतम् ॐ इन्द्रजालस्वरूपिण्यै नमः। ॐ अवस्थात्रयनिर्मुक्तायै नमः। ॐ गुणत्रयविवर्जितायै नमः। ॐ येष्णत्रयनिर्मुक्ताय नमः। ॐ सर्वरोगविवर्जितायै नमः। ॐ योगिध्यानन्तगम्यायै नमः। ॐ योगध्यानपरायणाय नमः। ॐ त्रयशिखविशेषाय मण्डलमध्यस्थाय नमः। ॐ वह्निमण्डलसंस्थिताय नमः। ॐ वायुमण्डलमध्यस्थाय नमः। ॐ। व्योममण्डलसंस्तुताय नमः। ॐ चक्रिकायै नमः। ॐ चक्रमध्यस्थायै नमः। ॐ चक्रमार्गप्रवर्तिन्यै नमः। कोकिलाकुलचक्रेशाय नमः। ॐ पक्षते नमः। ॐ पङ्क्तिपावन्यै नमः। सर्वसिद्धान्तमार्गस्थाय नमः। ॐ षड्वर्णवरवर्जिताय नमः। ॐ शतरुद्रहराय नमः। ॐ हन्त्रे नमः। ॐ सेनाय नमः। ॐ तिष्ठन्ते नमः। ॐ भावनाधिकाय नमः। ॐ लक्ष्मण योगाध्याय नमः। ताद्रूप्यगणनाकृते नमः। ॐ एकरूपाय नमः। ॐ अनेकरूपाय नमः। इन्दुरूपाय नमः। ॐ सदाकृतये नमः। सदाकृतये नमः। ॐ अक्षयकामनाय नमः। ॐ आग्नेयाय नमः। ॐ पार्थिवाय नमः। ॐ आप्याय नमः। ॐ वायव्याय नमः। व्योमकेतनये नमः। ॐ सत्यज्ञानात्मिकाय नमः। ॐ नन्दाय नमः। ॐ ब्राह्म्ये नमः। ॐ ब्रह्मण्ये नमः। ॐ सनातन्ये नमः। काय नमः। हिरण्यकेशिन्ये नमः। ॐ हेम्ने नमः। ॐ ब्रह्मसूत्रविचर्षणाय नमः। असङ्ख्येय पदार्थान्तस्वरसंजनवैखर्ये नमः। ॐ मधुजिह्वाय नमः। ॐ मधुमत्यै नमः। ॐ मधुमासोदाय नमः। ॐ माधवे नमः। ॐ माधव्यै नमः। लाटे चन्द्रसन्निभाय नमः। भ्रूमध्ये भास्कराकाराय नमः। सर्वताराकृतये हृदिने नमः। ॐ कृत्तिकादिभरण्यन्तनक्षत्रषष्ठिदोदयाय नमः। ॐ पद्माक्षे नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्म नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मये नमः। ॐ लक्ष्म्यै नमः। ॐ नित्यपुष्टायै नमः। ॐ विभावर्यै नमः। ॐ आदित्यै नमः। अशोकाय नमः। अमृताय नमः। दीप्ताय नमः। लोकशोकविनाशिन्यै नमः। धर्मनिलयाय नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। पद्महस्ताय नमः। ॐ पद्मविष्णुवक्षस्थलस्थिताय नमः। विष्णुपत्रेण प्रसन्नाक्षे नमः। नारायणसमासिताय नमः। दारिद्र्यध्वंसिन्यै नमः। देव्यै नमः। सर्वोपद्रवारिण्यै नमः। नवदुर्गाय नमः। महाकाल्यै नमः। ब्रह्मविष्णुशिवात्मकाय नमः। त्रिकालज्ञानसम्पन्नाय नमः। ॐ भुवनेश्वर्यै नमः। ॐ महालक्ष्मी अष्टोत्तरशतनामावलि पूजां समर्पयामि। श्रीललितादेवी अष्टोत्तर। ॐ रताय ह्रीं श्रीं श्री रताशृङ्गाङ्गमध्यस्थाय नमो नमः। हिमाचलमहावंशभावनाय नमो नमः। शङ्करार्धाङ्गसौन्दर्यशरीराय नमो नमः। लक्षणसौख्यविग्रहाय नमो नमः। माते सौन्दर्यलावण्याय नमो नमः। शशाङ्कशेखरप्राणवल्लभाय नमो नमः। सदा पञ्चदशात्मकस्वरूपाय नमो नमः। जन्माटिकघटककिरीटाय नमो नमः। कस्तूरितिलकोल्लासनिटलाय नमो नमः। वसुण्डकाङ्कित लसन्मस्तकाय नमो नमः। विकचाम्भूरुहदलोचनाय नमो नमः। शरच्छाङ्कय पुष्पाभनासिकाय नमो नमः। लसत्काञ्चनताटङ्कयुगलाय नमो नमः। मणिदर्पणसङ्कासकपोलाय नमो नमः। ताम्बूलपूरितस्मेरवदनाय नमो गिरीशबद्धमाङ्गल्यमङ्गलाय नमो नमः। पद्मवासाङ्कुशलसत्कराब्जाय नमो नमः। पद्मभैरव मन्दारसुमालिन्याय नमो नमः। सुवर्णकुम्भयुग्माकसुचाय नमो नमः। रमणीय चतुर्बाहु संयुक्ताय नमो नमः। कनकाङ्गदकेयूरभूषिताय नमो नमः। बृहत्सौर्णसौन्दर्यवसनाय नमो नमः। बृहन्निलम्बनरसजगनाय नमो नमः। सौभाग्यजातशृङ्गारमध्यमाय नमो नमः। दिव्यभूषणसन्तोहरञ्जिताय नमो नमः। पारिजातगुणाधिकपदाब्जाय नमो नमः। पद्मरागसङ्कासचरणाय नमो नमः। कामकोटिमहापद्मपीठस्थाय नमो नमः। श्रीकण्ठनेत्र कुमुदचन्द्रिकाय नमो नमः। सचामररमावाणी विजिताय नमो नमः। भक्तरक्षणदाक्षिण्यकटाक्षाय नमो नमः। भूतेशालिङ्गनोद्भुतपुलकाङ्गे नमो नमः। गजनकापाङ्गभीषणाय नमो नमः। सनकाल समाराजपादुकाय नमो नमः। देवर्षिभिस्त्वे मानवैभवाय नमो नमः। कलशोद्भवदूर्वासपूजिताय नमो नमः। ते पुत्रवत्सलाय नमः। चक्राय दिव्यमूर्तये नमो नमः। भक्तवत्सवैमुखवियोगाय नमः। मातृमण्डलसंयुक्तललिताय नमो नमः। भण्डदच्च महासत्त्वनाशनाय नमो नमः। क्रूरभण्डशिरच्छेदनिपुणाय नमो नमः। दात्रासुरादेशुदाय नमो नमः। चण्डमुण्डनिशुम्भादिखण्डनाय नमो नमः। रक्ताक्षरक्तजिह्वाशिष्णाय नमो नमः। महिषासुरदोर्वे। रुद्राय नमो नमः। अभ्रकेशमहोत्साहकारणाय नमो नमः। महेश्वरतत्पराय नमो निजपदमुखामचन्द्राय नमः। विज्ञानभावनाय नमः। जन्मजरागभञ्जनाय नमः। विजयमुक्तविज्ञानसिद्धाय नमः। राजराजाचर्यपदसरोजाय नमो न। सर्ववेदान्तसंसिद्धसुतृप्ताय नमो नमः। श्रीवीरभक्तविज्ञाननिधनाय नमो नमः। अशेषसुरेशाख्याय नमो सोमाणेषु कोदण्डमण्डिताय नमो न। च्यवनमाङ्गल्यमङ्गलाय नमो नमः। देवसमय शरीराय नमः। देवव्रतु महादेवी श्रीललितादेवी अष्टोत्तरशतनामावळि पूजां समर्पयामि। ओं दत्तात्रेय अष्टोत्तरशतनामावळि। ओं श्रीदत्ताय नमः। दत्ताय नमः। त्रिदत्ताय नमः। त्रयाय नमः। त्रिवरदाय नमः। अनुसूयाय नमः। अनसूया सोमनमे नमः। अवधूताय नमः। धर्माय नमः। धर्मपरायणाय नमः। धर्मपतये नमः। सिद्धाय नमः। योगपरायणां योगेच्छाय पङ्कजानं दिगम्बरां दिव्याम्बरां पीताम्बरां श्वेताम्बरं चित्राम्बरं बालायन बाहोत्राञ्जनेत्रां गिरिजां षड्भ्यां अक्षमानफलनिधानं सूर्येण बुधमधानेन वसङ्करेण मगरेण मङ्गलेन मौनेन गुरूपाय स्वरूपायन सहस्रशेषं सहस्राक्ष सहस्रपादं सहस्राष्टोत्तरशतनामावलि पूजां समर्पयामि। साईनाथ स्वागतं श्री साईनाथान् पादौ पूजां भक्तानुविज्ञाने सर्वाधानुपूजामि। सागरूपाय नमः। जानं पूजामि। भक्तिप्रभोत्पाय नमः। कटिं सर्वसन्तान मध्यं पूजामि। ब्रह्मचर्यप्रभास्ताय नमः। उदरं पूजामि। तापश्रेष्ठाय नमः। हृदयं पूजामि। निरालम्बनास्त्रपूजामि। बाहुपूजामि। भक्ताभीष्टप्रदान स्कन्दपूजामि। ज्ञानबुद्धिभार्य भूतगणपेश ज्ञानमुखं पूजामि। वर्षं समस्तं कन्नपूजं पालं पूजा पुण्यश्रमितं केशव नारायण माता गोविंदान विष्णु वासुदेव प्रमाण वामनाम से सर्वश्री नरसिंह श्री कृष्ण। ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, స్వాహ. నీరేల ఇవ్వరే అంబకు మంగళహారతి, మీరేల ఇవ్వరే హారతి, మీరేల ఇవ్వరే. జ్ఞాన విద్యలకెల్ల ప్రబలము లీలతో 16 వన్నెల మేలిమి బంగారు తల్లికి హారతి మీరేల ఇవ్వరే. పాదములకు పూజ చేయరే మా తల్లికిప్పుడు పారిజాతపు హారమివ్వరే. ఆణిముత్యపు హారములముల నూలు గజ్జల జోడు అందెల రవల పాపడ ముక్కు ముంగెర సమయముగా ధరించు తల్లికి హారతి మీరేల ఇవ్వరే. ఇంత పారాకేలననరే. రుద్రుని దేవికి చెంత నుండి పూజ చేయరే, చెంత నుండి పూజ చేయరే. శాంకరి ఓంకారి పేరుతో కుంకుమ సంగీత అలంకారికి పొంకమైన అలంకారికి హారతి మీరేల ఇవ్వారే. లక్ష ఒత్తుల జ్యోతి కూచారే. చెలులార మీరు పచ్చని పళ్ళెముల దాచారే. రక్షితంబుగాను వేదాక్షరముల హారతిని రాక్షస సంహారినికి ఇప్పుడు ముచ్చటాలరగా పాడుకొనుచు హారతి మీరేలయువారే. అంబకు మంగళ హారతి మీరేలయువారే. మంగళం కౌసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం. మంగళం వేద వేద్యాయ మేఘశ్యామలమూర్తయే పుంసామోహన రూపాయ పుణ్యశ్లోకాయ మంగళం. నమ పార్వతీపతే హర హర మహాదేవ. దివ్యానంద కర్పూర నీరాజనం సమర్పయామి. లక్ష్మీశ్వర సముద్రరాజతనయాం శ్రీరంగధామేశ్వరి దాసీభూత సమస్తదేవవనితాం లోకైకదీపాంకురం శ్రీమన్మందకటాక్షలబ్ధ విభోద్బ్రహ్మేంద్ర గంగాధరం త్వాం త్రైలోకకుటుంబినీం సరసిజాం వందే ముకుంద ప్రియాం. శుద్ధలక్ష్మీ మోక్షలక్ష్మీ జయలక్ష్మీ సరస్వతి శ్రీలక్ష్మీ వరలక్ష్మీ చ ప్రసన్న మమ సర్వదా. పరాంకుశోపాసమభీతిముద్రాంగరైహుం కమలాసనస్థం బాలార్కకోటి ప్రతిభాంతి నేత్రం భయమా జగదీశ్వరీం తాం. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే శరణ్యే త్రయంబకే దేవి నారాయణ నమోస్తుతే. శ్రీ మహాలక్ష్మి మహాగౌరీ దేవతాయ నమః. దివ్యమంత్ర పుష్పాంజలి సమర్పయామి. యాని కాని పాపాని జన్మాంతరకృతాని చ తాని తాని ప్రణశ్యంతి ప్రదర్శనం పదే పదే. పాపోహం పాపకర్మాహం పాపాత్మా పాప సంభవా త్రాహి మాం కృపయా దేవ శరణాగత వత్సలాన్యథా శరణం నాస్తి త్వమేవ శరణం మమ. తస్మాత్ కారుణ్య భావేన రక్ష రక్షో మహేశ్వరి రక్ష రక్షో జనార్దన. ఆత్మప్రదక్షిణ నమస్కారం సమర్పయ సాష్టాంగ నమస్కారం సమర్పయామి. ఛత్రం ఛదం చామర బీజం నృత్యం గీతం శ్రావయమాన్ ధోళికానారోహయామి గజానారోహయామి. భక్తోపచార శక్తోపచార రాజోపచార పూజాం సమర్పయామి. మంత్రహీనం క్రియాహీనం సిద్ధిహీనం యత్పూజితం. శ్రీ మహాలక్ష్మి షోడశోపచార సహస్రనామ అష్టోత్తర పూజ దత్తాత్రేయ అష్టోత్తర పూజ సాయినాథ షోడశోపచార పూజ లలిత అష్టోత్తర పూజ 32 మంది పూర్ణ మందార పూల పూజ పరమేశ్వర అర్పణమస్తు.